नित्यकर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वम् कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येत कर्मणः एवं प्रवर्तितं चक्रम् नानुवर्तयति हयः अघायुरिन्द्रियारामः मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थः नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन नानवाक्तमवाक्तव्यम् वर्त एव च कर्मणि यदि ह्यहं न वर्तेय जातु कर्मण्यकन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोकाः न कुर्याम् कर्म चेदहम् शङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः सक्ताः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदम् जनयेत् अज्ञानाम् कर्मसङ्गिनाम् जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् एवम् परम्परा प्राप्तम् इमम् राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप स एवायम् मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यम् ह्येतदुत्तमम् अर्जुन उवाच अपरम् भवतो जन्म परम् जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया. Including here in the United States, and I'm so honored to welcome him to the best congressional district in the country, mine. This is the 8th Congressional District of Illinois. Secondly, can you give a big round of applause to all the young people who are chanting today? I understand that some of them are as young as 3 years old. 3 years old, can you believe that? And what they have memorized, what they are chanting are timeless lessons that we will all learn from, but it's so impressive to see this group of people. Third and final point is this. My name is Raja Krishnamurthy. So I think it's only appropriate that I come to this celebration of the Gita and Sri Krishna. I think about the Bhagavad Gita a lot.
I swore my oath to the Constitution on the Bhagavad Gita. The timeless truths of the Bhagavad Gita, you all know. Have faith, do your duty, don't be attached to the results. Those are lessons that I try to apply in my own work in the United States Congress. But I have a lot of work to do. So next time, hopefully, one of these days, you will chant Bhagavad Gita in Washington, D.C. And maybe Sri Ganapati Sachinanda Swami will visit Washington, D.C. What do you think? So I close with my favorite saying, yesterday is history, tomorrow's a mystery, but today's a gift. That's why we call it the present. So I'm honored and blessed to be with you, to celebrate the Gita, and to celebrate Sri Ganapati Sachinanda Swami and all of these young people. Thank you so much, and God bless you. Jai Guru Datta. शास्त्रविदं पुण्यं यः पठेत् प्रयतः पुमान् कृष्णो पदमवाप्नोति भयशोकादिवर्जितः एकं शास्त्रं देवकीपुत्रगीतम् एको देवो देवकीपुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा ॐ श्रीकृष्णाय परमात्मने नमः अन्तवन्त इमे देहाः यज्ञस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारम् यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते ॐ श्रीपरमात्मने नमः अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धे जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेहं फलनिश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनाम् न्यूज नेशन अब व्हाट्सएप पर खबरों के ताजा अपडेट के लिए न्यूज नेशन के इस क्यूआर कोड को स्कैन करें।